श्रीशुक उवाच इन्द्रमेवं समादिश्य भगवान् विश्वभावनः पश्यतामनिमेषाणां तत्रैवान्तर्दधे हरिः तथाभियाचितो देवैऋषिराथर्वणो महान् मोदमान उवाचेदं प्रहसन्नेव भारत अपि वृन्दारकायूयन्न जानीथ शरीरिणां संस्थायां यस्त्वभिद्रोहो दुस्सहश्चेतनापहः जिजीविषूणां जीवानामात्मा प्रेष्ठ इहेप्सितः क उत्सहेत तं दातुं भिक्षमाणाय विष्णवे देवावूचुः किन्नु तद्दुस्त्यजं ब्रह्मन् पुंसां भूतानुकम्पिनां भवद्विधानां महतां पुण्यश्लोकेड्यकर्मणां नूनं स्वार्थपरो लोको न वेद परसङ्कटम् यदि वेदन याचेतनेति नाह यदीश्वरः ऋषिरुवाच धर्मं वः श्रोतुकामेन यूयं वै प्रत्युदाहृताः एष वः प्रियमात्मानं त्यजन्तं सन्त्यजाम्यहम् यो ध्रुवेणात्मना नाथा न धर्मं न यशः पुमान् ईहेत भूतदयया स शोच्यस्थावरैरपि एतावानव्ययो धर्मः पुण्यश्लोकैरुपासितः यो भूतशोकहर्षाभ्यामात्मा शोचति हृष्यति अहो दैन्यमहो कष्टं पारक्यैः क्षणभङ्गुरैः यन्नोपकुर्यादस्वार्थैर्मर्त्यस्वज्ञातिविग्रहैः श्रीशुक उवाच एवं कृतव्यवसितो दध्ययाथर्वणस्तनुम् परे भगवति ब्रह्मण्यात्मानं सन्नयं जहौ यत्राक्षासुमनो बुद्धिस्तत्त्वदृग्ध्वस्तबन्धनः आस्थितः परमं योगं न देहं बुबुधे गतम् अथेन्द्रो वज्रमुद्यम्य निर्मितं विश्वकर्मणा मुनेस्त्वस्थिभिरुत्सिक्तो भगवत्तेजसान्वितः युतो देवगणैः सर्वैर्गजेन्द्रोपर्यशोभत स्तूयमानो मुनिगणैस्त्रैलोक्यं हर्षयन्निव वृत्रमभ्यद्रवच्छत्रुमसुरानीकयूथपैः पर्यस्तमोजसा राजन् क्रुद्धो रुद्रैवान्तकम् ततः सुराणामसुरैरणः परमदारुणः त्रेतामुखे नर्मदायामासीद्वै प्रथमेऽन्तरे रुद्रैर्वसुभिरादित्यैरश्विभ्यां पितृवह्निभिः मरुद्भिर्भुभिः साध्यैर्विश्वे देवैर्मरुत्पतिम् दृष्ट्वा वज्रधरं शक्रं रोचमानं स्वया श्रिया नामृष्यन्नसुरा राजन्मृधे वृत्रपुरःसराः नमुचिशम्बरो नर्वाद्विमूर्धा वृषभोऽम्बरः हयग्रीवः शङ्कुशिरा विप्रचित्तिरयो मुखः पुलोमा वृषपर्वा च प्रहेतिर्हेतिरुत्कचः व्योमकेशो विरूपाक्षः कपिलोऽथ विभावसुः इल्वलो बल्वलश्चैव दन्दशूको वृषध्वजः कालनाभो महानाभो भूतसन्तापनो वृकः दैतेया दानवा यक्षा रक्षांसि च सहस्रशः सुमालिमालिप्रमुखाः कार्तस्वरपरिच्छदाः प्रतिषिध्येन्द्रसेनाग्र्यं मृत्योरपि दुरासदम् अभ्यद्रवन्नसम्भीताः सिंहनादेन दुर्मदाः गदासि परिघैर्बाणैः पाशमुद्गरतोमरैः शूलैः परश्वधैः खड्गैः शतघ्नीभिर्भुषुण्डिभिः सर्वतो वाकिरन्नस्त्रैः शस्त्रैश्च विबुधर्षभान् न ते दृश्यन्त सञ्छन्नाः शरजालैः समन्ततः पुङ्खानुपुङ्खैः पतितैः प्रावृषीव नभोघनैः न ते शस्त्रास्त्रबाणौघाव्यासेदुः सुरसैनिकान् छिन्नाः सिद्धपथे देवैर्लघुहस्तैः सहस्रधा अथ क्षीणास्त्रशस्त्रौघा गिरिशृङ्गद्रुमोपलैः अभ्यवर्षन् सुरबलं चिच्छिदुस्तांश्च पूर्ववत्
तानक्षतान् स्वस्तिमतो निशम्य शस्त्रास्त्रपूगैरथवृत्रनाथाः द्रुमैर्दृशद्भिर्विविधादृशुरुङ्गैरथाक्षिपंस्तत्र सुरेन्द्रसैनिकान् सर्वे प्रयासा अभवन् विमोघाः कृता देवगणेषु दैत्यैः कृष्णानुकूलेषु यथा महत्सु क्षुद्रैः प्रयुक्ता रुषतीरूक्षवाचः ते स्वप्रयासं वितथन्निरीक्ष्य हरावभक्ता हतयुद्धदर्पाः पलायनायाजिमुखे विसृज्य पतिं मनस्ते दधुरस्तसाराः वृत्रोऽसुरांस्ताननुगान् मनस्वी प्रधावतः प्रेक्ष्य बभाषयेतत् पलायितं प्रेक्ष्य बलं च भग्नं भयेन तीव्रेण विहस्य वीरः कालोपपन्नां रुचिरां मनस्वी उवाच वाचं पुरुषप्रवीरः हे विप्रचित्तेन मुचे पुलो मन्मया नरवंशं वरमे शृणुध्वम् जातस्य मृत्युर्ध्रुव एष सर्वतः प्रतिक्रिया यस्य न चेह कृप्ता लोको यशश्चाथ ततो यदि ह्यमुङ्को नाम मृत्युन्न वृणीत युक्तम् द्वौ सम्मता विह मृत्यु दुरापौ यद्ब्रह्मसन्धारणयाजितासुः कलेवरं योगरतो विजह्याद्यदग्रणीर्वीरशये निवृत्तः श्रीशुक उवाच त एवं शंसतो धर्मं वचः पत्युरचेतसः नैवागृह्णन् भयत्रस्ताः पलायनपरा नृप विशीर्यमाणां प्रतनामासुरीमसुरर्षभः कालानुकूलैस्त्रिदशैः काल्यमानामनाथवत् दृष्ट्वा तप्यतसंक्रुद्ध इन्द्रशत्रुरमर्षितः तान्निवार्यौजसा राजन्निर्भर्त्स्येदमुवाचः वृत्र उवाच किं व उच्चरिता मातुर्धावद्भिः पृष्ठतो हतैः न हि भीतवधश्लाघ्यो न स्वर्ग्यः शूरमानिनाम् यदि वः प्रधने श्रद्धासारं वाक्षुल्लका हृदि अग्रे तिष्ठतमात्रं मे न चेद्ग्राम्यसुखे स्पृहा एवं सुरगणान् क्रुद्धो भीषयन् वपुषा रिपून् व्यनदत्सु महाप्राणो येन लोका विचेतसः तेन देवगणाः सर्वे वृत्रविस्फोटनेन वै निपेतुर्मूर्च्छिता भूमौ यथैवाशनिना हताः ममर्दपद्भ्यां सुरसैन्यमातुरन्निमीलिताक्षं रणरङ्गदुर्मदः गाङ्कम्पयन्नुद्यतशूल ओजसा नालम्बनं यूथपतिर्यथोन्मदः विलोक्य तं वज्रधरोत्यमर्षितस्वशत्रवे भिद्रवते महागदाम् चिक्षेपतामापततीं सुदुस्सहाञ्जग्राह वामेन करेण लीलया स इन्द्रशत्रुः कुपितो भृशन्तया महेन्द्रवाहं गदयोरुविक्रमः जघानकुम्भस्थल उन्नदन्मृधे तत्कर्म सर्वे समपूजयन् नृप ऐरावतो वृत्रगदाभिमृष्टो विघूर्णितो दृःकुलिशाहतो यथा अपासरद्भिन्नमुखः सहेन्द्रो मुञ्चन्न सृक्सप्तधनुर्भृशार्तः न सन्नवाहाय विषण्णचेतसे प्रायुङ्क्तभूयः स गदां महात्मा इन्द्रो मृतस्यन्दिकराभिमर्षवीतव्यथः क्षतवाहो वतस्थे सतन्नृपेन्द्राहवकाम्यया रिपुं वज्रायुधं भ्रातृहणं विलोक्य स्मरंश्च तत्कर्मनृशं समं हशोकेन मोहेन हसञ्जगाद वृत्र उवाच दिष्ट्या भवान् मे समवस्थितो रिपुर्यो ब्रह्मः गुरुः भ्रातृः च दिष्ट्या नृणोद्याहमसत्तमत्वया मच्छूलनिर्भिन्नदृशधृदाचिरात् यो नोऽग्रजस्यात्मविदो द्विजातेर्गुरोरपापस्य च दीक्षितस्य विस्रभ्य खड्गेन शिरांशवृश्चः पशोरिवा करुणः स्वर्गकामः ह्रीश्रीदया कीर्तिभिरुज्ञितं त्वां स्वकर्मणा पुरुषादैश्च गर्ह्यम् कृच्छ्रेण मच्छूलविभिन्नदेहमस्पृष्टवह्निं समदन्तु गृध्राः अन्ये तु ये त्वानुनृशं समज्ञा यद्युद्यतास्त्राः प्रहरन्ति मह्यम् तैर्भूतनाथं सगणन्निशातत्त्रिशूलनिर्भिन्नगलैर्यजामि
अथो हरे मे कुलिशेन वीरहर्ता प्रमथ्येह शिरो यदीह तत्रानृणो भूतबलिं विधाय मनस्विनां पादरजः प्रपत्स्ये सुरेश कस्मान्न हिनोषि वज्रं पुरस्थिते वैरिणिमय्यमोघम् मा संशयिष्ठा भगदेव वज्रं स्यान्निष्फलं कृपणार्थेव याञ्चा नन्वेष वज्रस्तव शक्रतेजसा हरेर्दधीचेस्तपसा च तेजितः तेनैव शत्रुञ्जहि विष्णुयन्त्रितो यतो हरिर्विजयः श्रीर्गुणास्ततः अहं समाधाय मनो यथाह सङ्कर्षणस्तच्चरणारविन्दे त्वद्वज्ररम्होलुलितग्राम्यपाशो गतिं मुनेर्याम्यपविद्धलोकः पुंसां किलैकान्तधियां स्वकानां याः सम्पदो दिवि भूमौ रसायाम् नराति यस्माद्भयमुद्वेग आधिर्मदः कलिर्व्यसनं सम्प्रयासः त्रैवर्गिकाया सविघातमस्मत्पतिर्विधत्ते पुरुषस्य शक्र तेनानुमेयो भगवत्प्रसादो यो दुर्लभो किञ्चन गोचरोऽन्यैः अहं हरे तव पादैकमूलदासानुदासो भवितास्मि भूयः मनस्मरेतात्मपतेर्गुणान्नो गृणीत वाक्कर्म करोतु कायः न नाकपृष्ठन्न च पारमेष्ठ्यन्न सार्वभौमन्नरसाधिपत्यम् न योगसिद्धिरपुनर्भवं वा समञ्जसं त्वां विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगास्तन्यं यथा वत्सतराः क्षुधार्ताः प्रियं प्रिये वाध्युषितं विषण्णा मनोरविन्दाक्षदिदृक्षते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहेष्वासक्तचित्तेषु न नाथ भूयात् ऋषिरुवाच एवं जिहासुर्नृपदेहमाजौ मृत्युं परं विजयं मन्यमानः शूलं प्रगृह्याभ्यपतत्सुरेन्द्रं यथा महापुरुषं कैटभोप्सु ततो युगान्ताग्निकठोरजिह्वमाविध्यशूलं तरसा सुरेन्द्रः क्षिप्त्वा महेन्द्राय विनद्य धीरो हतोऽसि पापेति रुषा जगाद खापतन्तं ज्वलितं महोल्कवन्निरीक्ष्य दुष्प्रेक्ष्यमजातविक्लवः वज्रेण वज्रीशतपर्वणाच्छिनद्भुजं च तस्योरगभोगभोगम् छिन्नैकबाहुः परिघेण वृत्रः संरब्ध आसाद्य गृहीतवज्रम् हनौ तताडेन्द्रमथामरेशं वज्रश्च हस्तान्यपतन्मघोनः वृत्रस्य कर्मातिमहाद्भुतं तत्सुरासुराश्चारणसिद्धसङ्घाः अपूजयंस्तत्पुरुहूतसङ्कटं निरीक्ष्य हेति विचुक्रुशुर्भृशम् इन्द्रो न वज्रं जगृहे विलज्जितश्च्युतं स्वहस्तादरिसन्निधौ पुनः तमाह वृत्रो हर आत्तवज्रो जहि स्वशत्रुन्न विषादकालः युयुत्सतां कुत्रचिदाततायिनां जयः सदैकत्र न वै पराजयः विनैकमुत्पत्तिलयस्थितीश्वरं सर्वज्ञमाद्यं पुरुषं सनातनम् लोकाः सपाला यस्येमे श्वसन्ति विवशावशे द्विजा इवसि चाबद्धाः सकाल इह कारणम् ओजस्सहो बलं प्राणममृतं मृत्युमेव च तमज्ञाय जनो हेतुमात्मानं मन्यते जडः यथा दारुमयी नारी यथा यन्त्रमयो मृगः एवं भूतानि मघवन्नीशतन्त्राणि विद्धि भोः पुरुषः प्रकृतिर्व्यक्तमात्मभूतेन्द्रियाशयाः शक्नुवन्त्यस्य सर्गादौ न विना यदनुग्रहम् अविद्वानेवमात्मानं मन्यते नीशमीश्वरम् भूतैः सृजति भूतानि ग्रसते तानि वै स्वयम् आयुश्रीः कीर्तिरैश्वर्यमाशिषः पुरुषस्य याः भवन्त्येव हिते काले यथा निच्छोर्विपर्ययाः तस्मादकीर्तियशसोर्जयापजययोरपि समस्यात् सुखदुःखाभ्यां मृत्युजीवनयोस्तथा सत्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः
तत्र साक्षिणमात्मानं यो वेद न स बध्यते पश्यमान्निर्जितं शक्रवृक्णायुधभुजं मृधे घटमानं यथाशक्ति तव प्राणजिहीर्षया प्राणग्लहोऽयं समर इक्ष्वक्षो वाहनासनः अत्र न ज्ञायते मुष्यजयो मुष्यपराजयः। श्रीशुक उवाच इन्द्रो वृत्रवचः श्रुत्वा गतालीकमपूजयत् गृहीतवज्रः प्रहसंस्तमाह गतविस्मयः। इन्द्र उवाच अहो दानवसिद्धोऽसि यस्य ते मतिरीदृशी भक्तः सर्वात्मनात्मानं सुहृदं जगदीश्वरम् भवानतार्षीन्मायां वै वैष्णवीं जनमोहिनीं यद्विहायासुरं भावं महापुरुषतां गतः खल्विदं महदाश्चर्यं यद्रजः प्रकृतेस्तव वासुदेवे भगवति सर्वात्मनि दृढा मतिः यस्य भक्तिर्भगवति हरौ निःश्रेयसेश्वरे विक्रीडतो मृताम्भोधौ किं क्षुद्रैः खातकोदकैः। श्रीशुक उवाच इति ब्रुवाणावन्योन्यं धर्मजिज्ञासया नृप युधाते महावीर्याविन्द्रवृत्रौ युधाम्पती आविध्यपरिघं वृत्रः कार्ष्णाय समरिन्दमा इन्द्राय प्राहिणोद्घोरं वामहस्तेन मारिष स तु वृत्रस्य परिघङ्करं च करभोपमम् चिच्छेदयुगपद्देवो वज्रेण शतपर्वणा दोर्भ्यामुत्कृत्तमूलाभ्यां बभौ रक्तस्रवोऽसुरः छिन्नपक्षो यथा गोत्रः खाद्भ्रष्टो वज्रिणा हतः कृत्वा धरां हनुं भूमौ दैत्यो दिव्युत्तरां हनुं नभो गम्भीरवक्त्रेण लिलेहोल्बणजिह्वया दंष्ट्राभिः कालकल्पाभिर्ग्रसन्निव जगत्त्रयम् अतिमात्रं महाकाय आक्षिपं स्तरसा गिरीन् गिरिराट्पादचारीव पद्भ्यान्निर्दरयन्महीं जग्रासतं समासाद्य वज्रिणं सहवाहनम् महाप्राणो महावीर्यो महासर्प इव द्विपम् वृत्रग्रस्तन्तमालक्ष्य स प्रजापतयः सुराः हा कष्टमिति निर्विण्णाश्चुक्रुषुः समहर्षयः निगीर्णोऽप्यसुरेन्द्रेण न ममारोदरं गतः महापुरुषसन्नद्धो योगमायाबलेन च भित्त्वा वज्रेण तत्कुक्षिन्निष्क्रम्य बलभिद्विभुः उच्चकर्तशिरः शत्रोर्गिरिशृङ्गमिवौजसा वज्रस्तु तत्कन्धरमाशु वेगः कृन्तन् समन्तात् परिवर्तमानः न्यपातयत्तावदहर्गणेन योग्ज्योतिषामयने वार्त्रहत्ये तदा च खेदुन्दुभयो विनेदुर्गन्धर्वविद्याध्रमहर्षिसिद्धाः वार्त्रघ्नलिङ्गैस्तमभिष्टुवाना मन्त्रैर्मुदा कुसुमैरभ्यवर्षन् वृत्रस्य देहान्निष्क्रान्तमात्मज्योतिररिन्दमा पश्यतां सर्वलोकानां स्वलोकं समपद्यत। श्रीशुक उवाच वृत्रे हते त्रयो लोका विनाशक्रेण भूरिद सपालाह्यभवन् सद्यो विज्वरा निर्वृतेन्द्रियाः देवर्षिपितृभूतानि दैत्यदेवानुगाश्च ये प्रतिजग्मुस्वधिष्ण्यानि ब्रह्मेशेन्द्रादयस्ततः। राजोवाच इन्द्रस्यानिर्वृतेर्हेतुं श्रोतुमिच्छामि भो मुने येनासन् सुखिनो देवा हरेर्दुःखं कुतोऽभवत्। श्रीशुक उवाच वृत्रविक्रमसंविघ्नाः सर्वे देवाः सहर्षिभिः तद्वधायार्थयन्निन्द्रन्नैच्छद्भीतो बृहद्वधात्। इन्द्र उवाच भूस्त्रीजलद्रुमैरेनो विश्वरूपवधोद्भवम् विभक्तमनुगृह्णद्भिर्वृत्रहत्यां क्व मार्ग्म्यहम्। श्रीशुक उवाच
ऋषयस्तदुपाकर्ण्य महेन्द्रमिदमब्रुवन् मार्जयिष्याम भद्रन्ते हयमेधेनमास्मभैः हयमेधेन पुरुषं परमात्मानमीश्वरम् इष्ट्वा नारायणं देवं मोक्ष्यसेऽपि जगद्वधात् ब्रह्मः पितृः गोघ्नो मातृः चार्यः घवान् श्वादः पुल्कसको वापि शुद्धेरन्यस्य कीर्तनात् तमश्वमेधेन महामखेन श्रद्धान्वितोऽस्माभिरनुष्ठितेन हत्वापि स ब्रह्मचराचरं त्वन्न लिप्यसे किं खलनिग्रहेण। श्रीशुक उवाच एवं सञ्चोदितो विप्रैर्मरुत्वा नहनद्रिपुम् ब्रह्महत्याहते तस्मिन्नाससादवृषा कपिम् तयेन्द्रं स्मः सन्तप्तं निर्वृतिर्नामुमाविशत् ह्रीमतां हत्यया तप्तं सुखयन्त्यपि नो गुणाः तान् ददर्शानुधावन्तीं चण्डालीमिव रूपिणीम् जरया वेपमानाङ्गीं यक्ष्मग्रस्तामसृक्पटाम् विकीर्यपलितान् केशांस्तिष्ठतिष्ठेति भाषिणीम् मीनगन्ध्यसुगन्धेन कुर्वतीं मार्गदूषणम् नभो गतो दिशः सर्वाः सहस्राक्षो विशाम्पते प्रागुदीचीं दिशं दृष्ट्वा प्रविष्टो नृपमानसम् सावसत्पुष्करनालतन्तूनलब्धभोगो यदिहाग्निदूतः वर्षाणि साहस्रमलक्षितोऽन्तः सञ्चिन्तयन् ब्रह्मवधाद्विमोक्षम् तावत्त्रिणाकन्नहुषः शशास विद्यातपो योगबलानुभावः ससम्पदैश्वर्यमदान्धबुद्धिर्नीतस्थिरश्चाङ्गतिमिन्द्रपत्न्या ततो गतो ब्रह्मगिरोपहूतऋतं भरध्याननिवारितांहः पापस्तु दिग्देवतया हतौ जास्तन्नाभ्यभूदवितं विष्णुपद्या तञ्च ब्रह्मर्षयोऽभ्येत्य हयमेधेन भारत यथावद्दीक्षयाञ्चक्रुः पुरुषाराधनेन हि अथेज्यमाने पुरुषे सर्वभूतमयात्मनि अश्वमेधे महेन्द्रेण वितते ब्रह्मवादिभिः स वै त्वाष्ट्रवधो भूयानपि पापः परन्तप नीतस्तेनैव शून्याय नीहार इव भानुना स वाजिमेधेन यथोदितेन वितायमानेन मरीचिमिश्रैः दृष्ट्वापि यज्ञं पुरुषं पुराणमिन्द्रो महानासविधूतपापः इदं महाख्यानमशेषपाप्मनां प्रक्षालनं तीर्थपदानुकीर्तनम् भक्त्युच्छ्रयं भक्तजनानुवर्णनं महेन्द्रमोक्षं विजयं मरुत्वतः पठेयुराख्यानमिदं सदा बुधाः शृण्वन्त्यथो पर्वणि पर्वणीन्द्रियम् धन्यं यशस्यन्निखिलाघमोचनं रिपुञ्जयं स्वस्त्ययनं यथायुषम्। परीक्षिदुवाच रजस्तमस्वभावस्य ब्रह्मन् वृत्रस्य पाप्मनः नारायणे भगवति कथमासीद्दृढा रतिः देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणेन प्रायेणोपजायते रजोभिः समसङ्ख्याताः पार्थिवैरिह जन्तवः तेषां ये केचनेहन्ते श्रेयो वै मनुजादयः प्रायो मुमुक्षवस्तेषां केचनेह द्विजोत्तमाः मुमुक्षूणां सहस्रेषु कश्चिन्मुच्येत सिद्ध्यति मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुने वृत्रस्तु स कथं पापः सर्वलोकोपतापनः इत्थं दृढमतिः कृष्ण आसीत् सङ्ग्राम उल्बणे अत्र नः संशयो भूयान् श्रोतुं कौतूहलं प्रभो यः पौरुषेण समरे सहस्राक्षमतोषयत्। सूत उवाच परीक्षितोऽथ सम्प्रश्नं भगवान् बादरायणिः निशम्य श्रद्धधानस्य प्रतिनन्द्यवचोब्रवीत्। श्रीशुक उवाच
शृणुष्वावहितो राजन्नितिहासं पुरातनम् श्रुतं द्वैपायनमुखान्नारदाद्देवलादपि आसीद्राजा सार्वभौमः शूरसेनेषु वै नृप चित्रकेतुरिति ख्यातो यस्यासीत् कामधुङ्मही तस्य भार्या सहस्राणां सहस्राणि दशाभवन् सान्तानि कश्चापि नृपो न लेभे तासु सन्ततिम् रूपौदार्यवयो जन्म विद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैश्चिन्तावन्ध्यापतेरभूत् न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयन्नाभूवन् प्रीतिहेतवः तस्यैकदा तु भवनमङ्गिरा भगवान् ऋषिः लोकाननुचरन्नेतानुपागच्छद्यदृच्छया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यमुपासीदत्सुखासीनं समाहितः महर्षिस्तमुपासीनं प्रश्रयावनतङ्क्षितौ प्रतिपूज्य महाराजसमाभाष्येदमब्रवीत् अंगिरा उवाच अपि तेनामयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजा च सप्तभिः आत्मानं प्रकृतिष्वद्धा निधाय श्रेय आप्नुयात् राज्ञस्तथा प्रकृतयो नरदेवाहितादयः अपि दाराः सुतामात्या भृत्याः श्रेण्योऽथ मन्त्रिणः पौराजानपदा भूपा आत्मा च वशवर्तिनः यस्यात्मानुवशश्चेत् स्यात् सर्वे तद्वशगा इमे लोकाः सपाला यच्छन्ति सर्वे बलिमतन्द्रिताः आत्मनः प्रीतयेऽप्यात्मा परतः स्वत एव वा लक्ष्ये लब्धकामं त्वां चिन्तया शबलं मुखम् श्रीशुक उवाच एवं विकल्पितो राजन् विदुषा मुनिनापि सह प्रश्रयावनतोऽभ्याह प्रजाकामस्ततो मुनिम् चित्रकेतुरुवाच भगवन् किन्न विदितं तपोज्ञानसमाधिभिः योगिनां ध्वस्तपापानां बहिरन्तश्शरीरिषु तथापि पृच्छतो ब्रूयां ब्रह्मन्नात्मनि चिन्तितम् भवतो विदुषश्चापि चोदितस्त्वदनुज्ञया लोकपालैरपि प्रार्थ्याः साम्राज्यैश्वर्यसम्पदः न नन्दयन्त्यप्रजं मां क्षुतृक्षाममिवापरे तन्नः पाहि महाभागपूर्वैः सह गतं तमः यथा तरे मदुस्तारं प्रजया तद्विधेहिनः श्रीशुक उवाच इत्यर्थितः स भगवान् कृपालुर्ब्रह्मणः सुतः श्रपयित्वा चरुन्त्वाष्ट्रं त्वष्टारमयजद्विभुः ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणां च भारत नाम्ना कृतद्युतिस्तस्यै यज्ञोच्छिष्टमदाद्विभुः अथाह नृपतिं राजन् भवितैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यमिति ब्रह्मसुतो ययौ सापि तत्प्राशनादेव चित्रकेतोरधारयत् गर्भं कृतद्युतिर्देवी कृत्तिकाग्नेरिवात्मजम् तस्या अनुदिनं गर्भः शुक्लपक्ष इवोडुपः ववृधे शूरसेनस्य तेजसा शनकैर्नृप अथ काल उपावृत्ते कुमारः समजायत जनयन् शूरसेनानां शृण्वतां परमां मुदम् स राजा सुकुमारस्य स्नातः शुचिरलङ्कृतः वाचयित्वा शिशो विप्रैः कारयामास जातकम् तेभ्यो हिरण्यं रजतं वासांस्याभरणानि च ग्रामान् हयान् गजान् प्रादाद्धेनूनामर्बुदानि षट् ववर्षकामानन्येषां पर्जन्य इव देहिनाम् धन्यं यशस्यमायुष्यं कुमारस्य महात्मनः
कृच्छ्रलब्धेस्य राजर्षेस्तनयेऽनुदिनं पितुः यथा निःस्वस्य कृच्छ्राप्ते धने स्नेहोऽन्ववर्धत मातुस्त्वतितरां पुत्रे स्नेहो मोहसमुद्भवः कृतद्युतेः सपत्नीनां प्रजाकामज्वरोऽभवत् चित्रकेतोरतिप्रीतिः यथा दारे प्रजावती न तथान्येषु सञ्जज्ञे बालं लालयतोऽन्वहम् ताः पर्यतप्यन्नात्मानं गर्हयन्त्योऽभ्यसूयया अनपत्येन दुःखेन राज्ञश्चानादरेण च धिगप्रजां स्त्रियं पापां पत्युश्चागृहसम्मतां सप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृताम् दासीनां को नु सन्तापः स्वामिनः परिचर्यया अभीक्ष्णं लब्धमानानां दास्या दासीव दुर्भगाः एवं सन्दह्यमानानां सपत्न्याः पुत्रसम्पदा राज्ञो सम्मतवृत्तीनां विद्वेषो बलवानभूत् विद्वेषान्नष्टमतयस्त्रियो दारुणचेतसः गरन्ददुः कुमाराय विद्वेषात् नृपतिं प्रति कृतद्युतिरजानन्ती सपत्नीनामघं महत् सुप्त एवेति सञ्चिन्त्य निरीक्ष्य व्यचरद्गृहे शयानं सुचिरं बालमुपधार्य मनीषिणी पुत्रमानय मे भद्रे इति धात्रीमचोदयत् सा शयानमुपव्रज्य दृष्ट्वा चोत्तारलोचनम् प्राणेन्द्रियात्मभिस्त्यक्तं हतास्मीत्यपतद्भुवि तस्यास्तदा कण्यभृशातुरस्वरं घन्त्याः कराभ्यामुर उच्चकैरपि प्रविश्य राज्ञी त्वरयात्मजान्तिकं ददर्श बालं सहसामृतं सुतम् पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्टशिरोरुहाम्बरा ततो नृपान्तः पुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम् आगत्य तुल्यव्यसनाः सुदुःखितास्ताश्च व्यलीकं रुरुदुः कृतागसः श्रुत्वामृतं पुत्रमलक्षितान्तकं विनष्टदृष्टिः प्रपतन् स्खलन् पथि स्नेहानुबन्धैधितया शुचाभृशं विमूर्च्छितोऽनुप्रकृतिर्द्विजैर्वृतः पपातबालस्य सपादमूले मृतस्य विस्रस्तशिरोरुहाम्बरः दीर्घं श्वसन् बाष्पकलोपरोधतो निरुद्धकण्ठो न शशाक भाषितुम् पतिन्निरीक्ष्योरुषुचार्पितं तदा मृतं च बालं सुतमेकसन्ततिम् जनस्य राज्ञी प्रकृतेश्च हृद्रुजं सती दधाना विललापचित्रधा स्तनद्वयं कुङ्कुमपङ्कमण्डितं निषिञ्चति साञ्जनबाष्पबिन्दुभिः विकीर्यकेशान् विगलत्स्रजः सुतं शुशोच चित्रं कुररेव दुष्करम् अहो विधातस्त्वमतीव बालिशो यस्त्वात्मसृष्ट्यप्रतिरूपमीहसे परे तु जीवत्यपरस्य या मृतिः विपर्ययश्चेत्त्वमसि ध्रुवं परः न हि क्रमश्चेदिह मृत्युजन्मनोः शरीरिणामस्तु तदात्मकर्मभिः यस्नेहपाशो निजसर्गवृद्धये स्वयं कृतस्ते तमिमं विवृश्चसि त्वन्तातनार्हसि च मां कृपणामनाथान् त्यक्तुं विचक्ष्व पितरं तव शोकतप्तम् अञ्जस्तरेम भवता प्रजदुस्तरं यध्वान्तन्न याह्यकरुणेन यमेन दूरम् उत्तिष्ठता तत इमे शिशवो वयस्यास्त्वामाह्वयन्ति नृपनन्दनसंविहर्तुम् सुप्तश्चिरं ह्यशनया च भवान् परीतो भुङ्क्ष्वस्तनं पिब शुचो हरनस्वकानाम् नाहन्तनूजदृशे हतमङ्गला ते मुग्धस्मितं मुदितवीक्षणमाननाब्जम् किं वा गतोऽस्य पुनरन्वयमन्यलोकन्नीतो घृणेन न शृणोमि कलागिरस्ते श्रीशुक उवाच विलपन्त्यां मृतं पुत्रमिति चित्रविलापनैः चित्रकेतुर्भृशन्तप्तो मुक्तकण्ठोरुरोदः तयोर्विलपतोः सर्वे दम्पत्योस्तदनुव्रताः रुरुदुस्म नरा नार्यः सर्वमासीदचेतनम्
एवं कश्मलमापन्नन्नष्टसंज्ञमनायकम् ज्ञात्वाङ्गिरो नाम मुनिराजगामसनारदः। श्रीशुक उवाच ऊचतुर्मृतकोपान्ते पतितं मृतकोपमम् शोकाभिभूतं राजानं बोधयन्तौ सदुक्तिभिः कोऽयं स्यात्तव राजेन्द्र भवान् यमनुशोचति त्वञ्चास्य कतमः सृष्टौ पुरेदानीमतः परम् यथा प्रयान्ति संयान्ति स्रोतो वेगेन वालुकाः संयुज्यन्ते वियुज्यन्ते तथा कालेन देहिनः यथा धानासु वै धाना भवन्ति न भवन्ति च एवं भूतेषु भूतानि चोदितानीशमायया वयं च त्वं च ये चेमे तुल्यकालाश्चराचराः जन्ममृत्योर्यथा पश्चात् प्रागेव मधुना विभो भूतैर्भूतानि भूतेशः सृजत्यवतिहन्त्यजः आत्मसृष्टैरस्वतन्त्रैरनपेक्षोऽपि बालवत् देहेन देहिनो राजन् देहाद्देहोऽभिजायते बीजादेव यथा बीजं देह्यर्थ इव शाश्वतः देहदेह्यविभागोऽयमविवेककृतः पुरा जातिव्यक्तिविभागोऽयं यथा वस्तुनि कल्पितः नानात्वं जन्मनाशश्च क्षयो वृद्धिः क्रियाफलम् द्रष्टुश्च भान्त्यतद्धर्मा यथाग्नेर्दाह्यविक्रियाः तैमे देहसंयोगाद् आत्मन्याभान्त्यसद्ग्रहात् स्वप्ने यथा तथा नान्यध्यायेत् सर्वं भयं च यत् प्रसुप्तस्यानहं मानान्न घोरा भाति संसृतिः जानतोऽपि यथा तद्वद्विमुक्तस्यानहं मतेः तस्मादन्यन्मनोमात्रं जह्यहं ममतातमः वासुदेवे भगवति मनोधेह्यात्मनीश्वरे। श्रीशुक उवाच एवमाश्वासितो राजा चित्रकेतुर्द्विजोक्तिभिः विमृज्य पाणिना वक्त्रमाधिम्लानमभाषत। राजोवाच कौयुवाञ्ज्ञानसम्पन्नौ महिष्ठौ च महीयसाम् अवधूतेन वेषेण गूढाविह समागतौ चरन्ति ह्यवनौ कामं ब्राह्मणा भगवत्प्रियाः मादृशां ग्राम्यबुद्धीनां बोधायोन्मत्तलिङ्गिनः कुमारो नारदरुभुरङ्गिरा देवलोसितः अपान्तरतमो व्यासो मार्कण्डेयोऽथ गौतमः वसिष्ठो भगवान् रामः कपिलो बादरायणिः दूर्वासा याज्ञवल्क्यश्च जातु कर्ण्यस्तथारुणिः रोमशश्च्यवनो दत्त आसुरिः स पतञ्जलिः पराशरोऽथ मैत्रेयो भरद्वाजश्च आरुणः ऋषिर्वेदशिरा बोध्यो मुनिः पञ्चशिखस्तथा हिरण्यनाभः कौशल्यः श्रुतदेवः क्रतुध्वजः एते परे च सिद्धेशाश्चरन्ति ज्ञानहेतवः तस्माद्युवाङ्ग्राम्यपशोर्मम मुग्धधियः प्रभु अन्धे तमसि मग्नस्य ज्ञानदीप उदीर्यताम्। अंगिरा उवाच अहन्ते पुत्रकामस्य पुत्रदोऽस्म्यङ्गिरा नृप एष ब्रह्मसुतः साक्षान्नारदो भगवान् ऋषिः इत्थं त्वां पुत्रशोकेन मग्नं तमसि दुस्तरे अतदर्हमनुस्मृत्य महापुरुषगोचरम् अनुग्रहाद् भगवतः प्राप्ता वावामिह प्रभो ब्रह्मण्यो भगवद्भक्तो नावसीदितुमर्हति तदैव ते परं ज्ञानं ददामि गृहमागतः ज्ञात्वान्याभिनिवेशन्ते पुत्रमेवाददामहम् अधुना पुत्रिणां तापो भवतैवानुभूयते एवं दारागृहारायो विविधैश्वर्यसम्पदः शब्दादयश्च विषयाश्चला राजन् विभूतयः राज्यं महीबलं कोशो भृत्या मात्यसुहृज्जनाः
सर्वेऽपि शूरसेने मे शोकमोहभयार्तिदाः गन्धर्वनगरप्रख्याः स्वप्नमायामनोरथाः दृश्यमाना विनार्थेन न दृश्यन्ते मनोभवाः कर्माभिध्यायतो नानाकर्माणि मनसो भवन् अयं हि देहिनो देहो द्रव्यज्ञानक्रियात्मकः देहिनो विविधक्लेशसन्तापकृदुदाहृतः तस्मात् स्वस्थेन मनसा विमृश्य गतिमात्मनः द्वैते ध्रुवार्थविस्रम्भन्त्यजोपशममाविश भोजो नाम नृपस्वप्ने शत्रुग्रस्तान्न भोजनः दुःखं दुर्विषहं प्राप्तः शोकमोहभयार्दितः केचिद्विलुलुपुर्भोगानपरेवधिषुश्रितान् पूर्ववैरग्रहैर्जाया अन्य आत्मशिरोहरन् इत्थं दुरन्तदुःखौघादुत्थितस्तदनुस्मरन् तावद्भृशं सुनिर्विण्णो निर्जगाम ततो गृहात् दर्शयन्नात्मनात्मानं निस्सङ्गः शान्तविग्रहः प्रविष्टो ब्रह्मनिर्वाणं कुलायन्नाविदच्यतम् नारद उवाच इमां मन्त्रोपनिषदं प्रतीच्छ प्रयतो मम यान् धारयन् सप्तरात्रा द्रष्टा सङ्कर्षणं विभुम् यत्पादमूलमुपसृत्य नरेन्द्रपूर्वे शर्वादयो भ्रममिमं द्वितयं विसृज्य सद्यस्तदीयमतुलानधिकं महित्वं प्रापुर्भवानपि परन्न चिरादुपैति श्रीशुक उवाच अथ देवऋषिराजन् सम्परेतं नृपात्मजम् दर्शयित्वेति होवाच ज्ञातीनामनुशोचताम् नारद उवाच जीवात्मन् पश्य भद्रन्ते मातरं पितरं च ते सुहृदो बान्धवांस्तप्तान् शुचात्वत्कृतया भृशम् कलेवरं स्वमाविश्य शेषमायुः सुहृद्वृतः भुङ्क्ष्व भोगान् पितृप्राप्तानधितिष्ठ नृपासनम् जीव उवाच कस्मिन् जन्मन्यमी ब्रह्मन् पितरो मातरो भवन् कर्मभिर्भ्राम्यमाणस्य देवतिर्यन्द्रयोनिषु बन्धुज्ञात्यरिमध्यस्थमित्रोदासीनविद्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मिथः यथा वस्तूनि पण्यानि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो ह्यनित्यो दृश्यते नृषु यावद्यस्य हि सम्बन्धो ममत्वं तावदेव हि एवं योनिगतो जीवः स नित्यो निरहङ्कृतः यावद्यत्रोपलभ्येत तावत् स्वत्वं हि तस्य तत् एष नित्यो व्ययः सूक्ष्म एकः सर्वाश्रयस्वदृक् आत्ममायागुणैर्विश्वमात्मानं सृजते प्रभुः न ह्यस्यातिप्रियः कश्चिन्नाप्रियः स्वः परोऽपि वा एकः सर्वधियान् द्रष्टा कर्तॄणां गुणदोषयोः नादत्त आत्मा हि गुणं न दोषं न क्रियाफलम् उदासीन इवासीनः परावरदृगीश्वरः श्रीशुक उवाच इत्युदीर्यगतो जीवो ज्ञातयस्तस्य ते तदा विस्मिता मुमुचुः शोकं छित्त्वात्मस्नेहशृङ्खलाम् नित्यज्ञातयो ज्ञातेर्देहं कृत्वोचिताः क्रियाः तत्यजुर्दुस्त्यजं स्नेहं शोकमोहभयार्तिदम् बालघ्न्यो व्रीडितास्तत्र बालहत्याहतप्रभाः बालहत्याव्रतं चेरुर्ब्राह्मणैर्यन्निरूपितम् यमुनायां महाराजस्मरन्त्यो द्विजभाषितम् स इत्थं प्रतिबुद्धात्मा चित्रकेतुर्द्विजोक्तिभिः गृहान्धकूपान्निष्क्रान्तः सरः पङ्कादिवद्विपः कालिन्द्यां विधिवत् स्नात्वा कृतपुण्यजलक्रियः मौनेन संयतप्राणो ब्रह्मपुत्राववन्दत
अथ तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवान्नारदः प्रीतो विद्यामेतामुवाचः। नारद उवाच नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः संकर्षणाय च नमो विज्ञानमात्राय परमानन्दरूपिणे आत्मारामाय शान्ताय निवृत्तद्वैतदृष्टये आत्मानन्दानुभूत्यैव सम्यक् त्यक्तोर्मये नमः हृषीकेशाय महते नमस्तेऽनन्तमूर्तये मनस्युपरते प्राप्य य एको मनसा सह अनामरूपचिन्मात्रः सोऽव्ययः सदसत्परः यस्मिन्निदं यतश्चेदन्तिष्ठत्यप्येति जायते मृन्मयेष्विव मृज्जातिस्तस्मै ते ब्रह्मणे नमः यन्न स्पृशन्ति न विदुर्मनो बुद्धीन्द्रियासवः अन्तर्बहिश्च विततं व्योमवत्तन्नतोऽस्म्यहम् देहेन्द्रियप्राणमनोधियो मे यदंशविद्धाः प्रचरन्ति कर्मसु नैवान्यदालोहमिव प्रतप्तं स्थानेषु तद्द्रष्टपदेशमेमि। ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतये सकलसात्वतपरिवृढनिकरकरकमलकुड्मलोपलालितचरणारविन्दयुगल परमपरमेष्ठिन्नमस्ते। श्रीशुक उवाच भक्तायैतां प्रपन्नाय विद्यामादिश्य नारदः ययावङ्गिरसा साकं धाम स्वायम्भुवं विभो चित्रकेतुस्तु विद्यान्तां यथा नारदभाषितां धारयामास सप्ताहमभक्षः सुसमाहितः ततश्च सप्तरात्रान्ते विद्यया धार्यमाणया विद्याधराधिपत्यं सलेभे प्रतिहतन् नृपः ततः कतिपयाहोभिर्विद्ययेद्धमनो गतिः जगामदेवदेवस्य शेषस्य चरणान्तिकम् मृणालगौरं शितिवाससं स्फुरत्किरीटकेयूरकटित्रकङ्कणम् प्रसन्नवक्त्रारुणलोचनं वृतं ददर्श सिद्धेश्वरमण्डलैः प्रभुम् तद्दर्शनध्वस्तसमस्तकिल्बिषस्वच्छामलान्तःकरणोऽभ्ययान्मुहुः प्रवृद्धभक्त्या प्रणयाश्रुलोचनः प्रहृष्टरोमा तमनादिपूरुषम् स उत्तमश्लोकपदाब्जविष्टरं प्रेमाश्रुलेशैरुपसेचयन्मुहुः प्रेमोपरुद्धाखिलवर्णनिर्गमो नैवाशकत्तं प्रसमीडितुं चिरम् ततः समाधाय मनो मनीषया बभाष एतत्प्रतिलब्धवाग्रसः नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतशास्त्रविग्रहम् चित्रकेतुरुवाच अजितजितः सममतिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्तेऽपि च भजतामकामानां यात्मदोतिकरुणः तव विभवः खलु भगवन् जगदुदयस्थितिलयावनादीनि विश्वसृजस्तें शांशास्तत्र मृषा स्पर्धन्ति पृथगभिमत्या परमाणुपरममहतोस्त्वमाद्यन्तान्तरवर्ती त्रयविधुरः आदावन्ते च सत्त्वानां यद्ध्रुवन्तदेवान्तरकालेऽपि क्षित्यादिभिरेष किलावृतः सप्तभिर्दशगुणोत्तरैराण्डकोशः यत्र भगवत्यणुभ्योऽणुकल्पः सहाण्डकोटिभिस्तदनन्तम् विषयतृषो नरपशवो य उपासते विभूतिर्न परन्त्वाम् तेषामाशिष ईश तदनु विनश्यन्ति यथा राजकुलम् कामधियस्त्वयीश रचिता न पुनरारोहन्ति यथा करम्भबीजानि ज्ञानात्मन्यगुणमये गुणगणतोऽस्य द्वन्द्वजालानि जितमजित तदा भवता यदाह भागवतं धर्ममनवद्यम् निष्किञ्चना ये मुनय आत्मा रामा यमुपासते पवर्गाय विषममतिर्न यत्र नृणान् त्वमहमिति मम तवेति च योऽन्यत्र
विषमधिया रचितः सह्यशुद्धः क्षयिष्णुरधर्मबहुलः कः क्षेमो निजपरयोः कियानर्थस्वपरद्रुहा धर्मेण स्वद्रोहात्तव कोपः परसंपीडया च तथा धर्मः न व्यभिचरति तवेक्षायया ह्यभिहितो भागवतो धर्मः स्थिरचरसत्त्वकदम्बेष्वपृथग्धियो य उपासते त्वार्याः न हि भगवन्न घटितमिदम् त्वद्दर्शनान्नृणामखिलपापक्षयः यन्नाम सकृच्छ्रवणात् पुल्कसकोऽपि विमुच्यते संसारात् अथ भगवन्वयमधुना त्वदवलोकपरिमृष्टाशयमलाः सुरऋषिणा यदुदितं तावकेन कथमन्यथा भवति विदितमनन्तसमस्तं तव जगदात्मनो जनैरिहाचरितम् विज्ञाप्यं परमगुरोः कियदिह सवितुरिव खद्योतैः नमस्तुभ्यं भगवते सकलजगत्स्थितिलयोदयेशाय दुरवसितात्मगतये कुयोगिनान् नमः परमहंसाय यं वैश्वसन्तमनो विश्वसृजश्वसन्ति यञ्चेकितानमनुवृत्तय उच्चकन्ति भूमण्डलं सर्षपायति यस्य मूर्ध्नि तस्मै नमो भगवतेस्तु सहस्रमूर्ध्ने श्रीशुक उवाच संस्तुतो भगवानेवमनन्तस्तमभाषत विद्याधरपतिं प्रीतश्चित्रकेतुं कुरुद्वः श्रीभगवानुवाच यन्नारदाङ्गिरोऽभ्यान्ते व्याहृतं मम शासनं संसिद्धोऽसि तया राजन् विद्यया दर्शनाच्च मे अहं वै सर्वभूतानि भूतात्मा भूतभावनः शब्दब्रह्म परं ब्रह्म ममोभे शाश्वती तनु लोके विततमात्मानं लोकञ्चात्मनि सन्ततम् उभयं च मया व्याप्तं मयि चैवोभयं कृतं यथा सुषुप्तः पुरुषो विश्वं पश्यति चात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्न उत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञाय तद्द्रष्टारं परं स्मरेत् येन प्रसुप्तः पुरुषस्वापं वेदात्मनस्तदा सुखं च निर्गुणं ब्रह्म तमात्मानमवैहि माम् उभयं स्मरतः पुंसः प्रस्वापप्रतिबोधयोः अन्वेति व्यतिरिच्येततज्ज्ञानं ब्रह्म तत्परम् यद्येष विस्मृतः पुंसो मद्भावो भिन्न आत्मनः ततः संसार एकस्य देहाद्देहो मृतेर्मृतिः लब्ध्वेऽहमानुषीं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न बुध्येत न क्वचित् क्षेममाप्नुयात् स्मृत्वेहायां परिक्लेशं ततः फलविपर्ययम् नोभयं चाप्यनीहायां पश्यंस्तद्विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वाते दम्पती क्रियाः ततो निवृत्तिरप्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्ययं बुद्ध्वा नृणां विद्याभिमानिनाम् आत्मनश्च गतिं सूक्ष्मां स्थानत्रयविलक्षणाम् दृष्टश्रुताभिर्मात्राभिः विमुक्तस्वेन तेजसा ज्ञानविज्ञानसन्तृप्तो मद्भक्तः पुरुषो भवेत् एतावानेव मनुजैर्योगनैपुण्यबुद्धिभिः स्वार्थः सर्वात्मना ज्ञेयो यत्परात्मैकदर्शनम् त्वमेतच्छ्रद्धया राजन्न प्रमत्तो वचो मम ज्ञानविज्ञानसम्पन्नो धारयन्नाशुशुध्यति श्रीशुक उवाच आश्वास्य भगवानित्थं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततश्चान्तर्दधे हरिः श्रीशुक उवाच यतश्चान्तर्हितोऽनन्तस्तस्यै कृत्वादिशे नमः विद्याधरश्चित्रकेतुश्चचार गगने चरः सलक्षं लक्षवर्षाणामव्याहतबलेन्द्रियः
स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमीश्वरम् एकदा स विमानेन विष्णुदत्तेन भास्वता गिरिशं ददृशे गच्छन् परीतं सिद्धचारणैः आलिङ्ग्याङ्कीकृतान् देवीं बाहुना मुनिसंसदि उवाच देव्यां शृण्वन्त्यां जहासोच्चैस्तदन्तिके चित्रकेतुरुवाच एष लोकगुरुः साक्षाद्धर्मं वक्ता शरीरिणाम् आस्ते मुख्यः सभायां वै मिथुनी भूय भार्यया जटाधरस्तीव्रतपा ब्रह्मवादी सतां पतिः अङ्के कृत्य स्त्रियञ्चास्ते गतह्रीः प्राकृतो यथा प्रायशः प्राकृताश्चापि स्त्रियं रहसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियम् भगवानपि तच्छ्रुत्वा प्रहस्यागाधधीर्नृप तूष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः इत्यतद्वीर्यविदुषि ब्रुवाणे बह्वशोभनम् रुषाः देवी धृष्टाय निर्जितात्माभिमानिने पार्वत्युवाच अयं किमधुना लोके शास्ता दण्डधरः प्रभुः अस्मद्विधानान् दुष्टानान् निर्लज्जानां च विप्रकृत् न वेदधर्मं किल पद्मयोनिर्न ब्रह्मपुत्रा भृगुनारदाद्याः न वै कुमारः कपिलो मनुश्च येनो निषेधन्त्यतिवर्तिनं हरम् येषामनुध्येयपदाब्जयुग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयम् यः क्षत्रबन्धुः परिभूय सूरीन् प्रशास्ति धृष्टस्तदयं हि दण्ड्यः नायमर्हति वैकुण्ठपादमूलोपसर्पणम् सम्भावितमतिस्तब्धः साधुभिः पर्युपासितम् अतः पापीयसीं योनिमासुरीं याहि दुर्मते यथेह भूयो महतान्न कर्तामुत्र किल्बिषम् श्रीशुक उवाच एवं शप्तश्चित्रकेतुर्विमानादवरुह्य सः प्रसादयामास सतीं मूर्ध्ना नम्रेण भारत चित्रकेतुरुवाच प्रतिगृह्णामि ते शापमात्मनोऽञ्जलिनाम्बिके देवैर्मर्त्याय यत्प्रोक्तं पूर्वदिष्टं हि तस्य तत् संसारचक्र एतस्मिन् जन्तुरज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मानपरश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यतेऽत्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कः शापः कोऽन्वनुग्रहः कः स्वर्गो नरकः को वा किं दुःखं सुखमेव च एकः सृजति भूतानि भगवानात्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः न तस्य कश्चिद्दयितः प्रतीपो न ज्ञाति बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य कुतोऽनुरागः कुत एव रोषः तथापि तच्छक्तिविसर्ग येषां सुखाय दुःखाय हिताहिताय बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृतये च कल्पते अथ प्रसादयेन त्वां शापमोक्षाय भामिनी यन्मन्यसे असाधूक्तं मम तत्क्षम्यतां सती बादरायणिरुवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दमा जगामस्वविमानेन पश्यतोस्मयतोस्तयोः ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत् देवर्षिदैत्यसिद्धानां पार्षदानां च शृण्वताम् देवदेव उवाच दृष्टवत्यसि शुश्रोणिहरेरद्भुतकर्मणः माहात्म्यं भृत्यभृत्यानां निःस्पृहाणां महात्मनां नारायणपराः सर्वे न कुतश्चन बिभ्यति
स्वर्गापवर्गनरकेष्वपि तुल्यार्थदर्शिनः देहिनां देहसंयोगाद्द्वन्द्वानीश्वरलीलया सुखं दुःखं मृतिर्जन्मशापानुग्रह एव च अविवेककृतः पुंसो ह्यर्थभेद इहात्मनि गुणदोषविकल्पश्च भिदेव स्वप्नकल्पिता वासुदेवे भगवति भक्तिमुद्वहतां नृणाम् ज्ञानविज्ञानवीर्याणान्न हि कश्चिद्व्यपाश्रयः नाहं विरिञ्चो न कुमारनारदौ न ब्रह्मपुत्रा मुनयः सुरेशाः विदामयस्येहितमंशकांशका न तत्स्वरूपं पृथगीशमानिनः न ह्यस्यातिप्रियः कश्चिन्नाप्रियः स्वः परोऽपि वा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभागश्चित्रकेतुः प्रियोऽनुगः सर्वत्र समदृक्शान्तो ह्यहं चैवाच्युतप्रियः तस्मान्न विस्मयः कार्यः पुरुषेषु महत्सु च महापुरुषभक्तेषु शान्तेषु समदर्शिषु श्रीशुक उवाच इति श्रुत्वा भगवतः शिवस्योमाभिभाषितम् बभूव शान्तधीराजन् देवी विगतविस्मया इति भागवतो देव्याः प्रतिशप्तुमलन्तमः मूर्ध्ना सञ्जगृहे शापमेतावत्साधुलक्षणम् जज्ञे त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रितः वृत्र इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि वृत्रस्यासुरजातेश्च कारणं भगवन्मतेः इतिहासमिमं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धाद्विमुच्यते य एतत्प्रातरुत्थाय श्रद्धया वाग्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम् पृश्निस्तु पत्नी सवितुः सावित्रीं व्याहृति त्रयीम् अग्निहोत्रं पशुं सोमं चातुर्मास्यं महामखान् सिद्धिर्भगस्य भार्याङ्गमहिमानं विभुं प्रभुम् आशिषं च वरारोहां कन्यां प्रासूतसुव्रताम् धातुः कुहुस्सिनीवालीराका चानुमतिस्तथा सायं दर्शमथ प्रातः पूर्णमासमनुक्रमात् अग्नीन् पुरेष्यानाधत्तक्रियायां समनन्तरः चर्षणी वरुणस्यासीद्यस्याञ्जातो भृगुः पुनः वाल्मीकिश्च महायोगी वल्मीकादभवत् किल अगस्त्यश्च वसिष्ठश्च मित्रा वरुणयो ऋषि रेतस्सिषिचतुः कुम्भे उर्वश्यासन्निधौ द्रुतम् रेवत्यां मित्र उत्सर्गमरिष्टं पिप्पलं व्यधात् पौलोम्यामिन्द्र आधत्तत्रीन् पुत्रानिति न श्रुतम् जयन्तं वृषभन्तात तृतीयं मेढुषं प्रभुः उरुक्रमस्य देवस्य मायावामनरूपिणः कीर्तौ पत्न्यां बृहच्छ्लोकास्तस्यासन् सौभगादयः तत्कर्मगुणवीर्याणि कश्यपस्य महात्मनः पश्चाद्वक्ष्यामहेदित्यां यथैवावततारः अथ कश्यपदायादान् दैतेयान् कीर्तयामि ते यत्र भागवतः श्रीमान् प्रह्लादो बलिरेव च दितेर्द्वावेव दायादौ दैत्यदानववन्दितौ हिरण्यकशिपुर्नाम हिरण्याक्षश्च कीर्तितौ हिरण्यकशिपोर्भार्या कयाधुर्नाम दानवी जम्भस्य तनया दत्ता सुषुवे चतुरः सुतान् सह्लादं प्रागनुह्लादं प्रह्लादं ह्लादमेव च तत्स्वसा सिंहिका नाम राहुं विप्रचितो ग्रहीत् शिरोहरद्यस्य हरिश्चक्रेण पिबतोऽमृतम् संलादस्य कृतिर्भार्या सूतपञ्चजनं ततः
लादस्य धमनिर्भार्या सूतवातापि मिल्वलम् योगस्त्यायात्वतिथये पेचे वातापि मिल्वलः अनुह्लादस्य सूर्म्यायां बाष्कलो महिषस्तथा विरोचनस्तु प्राह्लादिर्बलिस्तस्याभवत् किल बाणज्येष्ठं पुत्रशतमशनायान्ततोऽभवत् तस्यानुभावः सुश्लोक्यः पश्चादेवाभिधास्यते बाणस्त्वाराध्यगिरिशं लेभे तद्गणमुख्यताम् यत्पार्श्वे भगवानास्ते अद्यापि पुरपालकः मरुतश्च दितेः पुत्राश्चत्वारिंशन्नवाधिकाः त आसन्न प्रजाः सर्वे नीता इन्द्रेण सात्मताम् राजोवाच कथन्त आसुरं भावमपोह्य उत्पत्तिकं गुरो इन्द्रेण प्रापिताः सात्म्यं किं तत्साधुकृतं हितैः इमे श्रद्दधते विद्वन् ऋषयो हि मया सह परिज्ञानाय भगवंस्तन्नो व्याख्यातुमर्हसि सूत उवाच तद्विष्णुरातस्य सबादराय निर्वचो निशम्याधृतमर्थवन्मुनिः सभाजयंस्तन्निभृतेन चेतसा जगादसत्रायण सर्वदर्शनः श्रीशुक उवाच हतपुत्रादितिः शक्रपार्ष्णिग्राहेण विष्णुना मन्युना शोकदीप्तेन ज्वलन्ती पर्यचिन्तयत् कदानुभ्रातृहन्तारम् इन्द्रियाराममुल्बणम् अक्लिन्नहृदयं पापं घातयित्वा स्वपे सुखम् कृमिविड्भस्मसंज्ञान्ते यस्येषाभिहितस्य वा भूतधृक्तत्कृते स्वार्थं किं वेद निरयो यतः आशासानस्य तस्येदं ध्रुवमुन्नद्धचेतसः मदशोषणमिन्द्रस्य भूयाद्येन सुतो हि मे इति भावेन सा भर्तुराचचारा सकृत्प्रियम् शुश्रूषयानुरागेण प्रश्रयेण दमेन च भक्त्या परमया राजन्मनोज्ञैर्वल्गुभाषितैः मनोजग्राहभावज्ञा सुस्मितापाङ्गवीक्षणैः एवं स्त्रिया जडीभूतो विद्वानपि विदग्धया बाढमित्याह विवशो नैतच्चित्रं हि योषिति विलोक्यैकान्तभूतानि भूतान्यादौ प्रजापतिः स्त्रियञ्चक्रे स्वदेहार्धाम्यया पुंसां मतिर्हृता एवं शुश्रूषितस्तात भगवान् कश्यपस्त्रिया प्रहस्य परमप्रीतो दितिमाहाभिनन्द्य च कश्यप उवाच वरं वरयवामोरुप्रीतस्तेऽहमनिन्दिते स्त्रीणां भर्तरि सुप्रीते कः काम इह चागमः पतिरेव हि नारीणां दैवतं परमं स्मृतं मानसः सर्वभूतानां वासुदेवः श्रियः पतिः स एव देवतालिङ्गैर्नामरूपविकल्पितैः युज्यते भगवान् पुंभिस्त्रीभिश्च पतिरूपधृक् तस्मात् पतिव्रता नार्यः श्रेयः कामाः सुमध्यमे यजन्तेऽनन्यभावेन पतिमात्मानमीश्वरम् यो हन्त्वयार्चितो भद्रे ईदृग्भावेन भक्तितः किन्ते सम्पादये काममसतीनां सुदुर्लभम् दितिरुवाच वरदोऽसि यदि ब्रह्मन् पुत्रमिन्द्रहणं वृणे अमृत्युं मृतपुत्राहं येन मे घातितौ सुतौ निशम्य तद्वचो विप्रो विमनाः पर्यतप्यत अहो अधर्मः सुमहानद्य मे समुपस्थितः अहो अद्येन्द्रियारामो योषिन्मय्येष मायया गृहीतचेताः कृपणः पतिष्ये नरके ध्रुवम् कोतिक्रमोऽनुवर्तन्त्याः स्वभावमिह योषितः धिङ्मां बता बुधं स्वार्थे यदहन्त्वजितेन्द्रियः शरच्चन्द्रोपमं वक्त्रं वचश्च श्रवणामृतम् हृदयं क्षुरधाराभं स्त्रीणां को वेद चेष्टितम्
न हि कश्चित् प्रियस्त्रीणाम् अञ्जसा स्वाशिषात्मनाम् पतिं पुत्रं भ्रातरं वा घ्नन्त्यर्थे घातयन्ति हि प्रतिश्रुतं ददामीति वचस्तन्न मृषा भवेत् वधन्नार्हति चेन्द्रोऽपि तत्रेदमुपकल्पये इति सञ्चिन्त्य भगवान् मारीचः कुरुनन्दन उवाच किञ्चित् कुपित आत्मानं च विगर्हयन् कश्यप उवाच पुत्रस्ते भविता भद्रे इन्द्रः देवबान्धवः संवत्सरं व्रतमिदं यद्यञ्जो धारयिष्यसि दितिरुवाच धारयिष्ये व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चेह निषिद्धानि न व्रतं घ्नन्ति यान्युत कश्यप उवाच न हिंस्यात् सर्वभूतानि न शपेन्नानृतं वदेत् न छिन्द्यान्न खरोमाणि न स्पृशेद्यदमङ्गलम् नाप्सुस्नायान्न कुप्येत न सम्भाषेत दुर्जनैः न वसीता धौतवासस्रजं वा विधृतां क्वचित् नोच्छिष्टं चण्डिकान्नं च सामिषं वृषलाहृतम् भुञ्जीतोदक्यया दृष्टं पिबेन्नाञ्जलिना त्वपः नोच्छिष्टा स्पृष्टसलिला सन्ध्ययोर्मुक्तमूर्धजा अनर्चिता संयतवाक्ना संवीता बहिश्चरेत् नाधौतपादा प्रयतानार्द्रपान्नाप्युदक्षिराः शयीतनापराङ्नान्यैर्न नग्ना न च सन्ध्ययोः धौतवासा शुचिर्नित्यं सर्वमङ्गलसंयुता पूजयेत् प्रातराशात् प्राग्गोविप्रान् श्रियमच्युतम् स्त्रियो वरवतीश्चार्चेत् स्रग्गन्धबलिमण्डनैः पतिञ्चार्च्योपतिष्ठेतध्यायेत् कोष्ठगतं च तम् संवत्सरं पुंसवनं व्रतमेतदविच्युतम् धारयिष्यसि चेत् तुभ्यं शक्रः भविता सुतः श्रीशुक उवाच बाढमित्यभ्युपेत्याथ दितिराजन्महामनाः कश्यपाद्गर्भमाधत्तव्रतं चाञ्जो दधारसा मातृश्वसुरभिप्रायमिन्द्र आज्ञायमानद शुश्रूषणेनाश्रमस्थान् दितिं पर्यचरत्कविः नित्यं वनात् सुमनसः फलमूलसमित्कुशान् पत्राङ्कुरमृदापश्च काले काल उपाहरत् एवं तस्या व्रतस्थाया व्रतच्छिद्रं हरिर्नृप प्रेप्सुः पर्यचरज्जिह्मो मृगहेव मृगाकृतिः नाध्यगच्छद्व्रतच्छिद्रं तत्परोऽथ महीपते चिन्तां तीव्राङ्गतः शक्रः केन मे स्याच्छिवन्त्विह एकदा सा तु सन्ध्यायामुच्छिष्टा व्रतकर्षिता अस्पृष्टवार्यधौताङ्घ्रिः सुष्वापविधिमोहिता लब्ध्वा तदन्तरं शक्रो निद्रोपहतचेतसः दितेः प्रविष्ट उदरं योगेशो योगमायया चकर्त सप्तधा गर्भं वज्रेण कनकप्रभम् रुदन्तं सप्तधैकैकं मारोदीरिति तान् पुनः ते तमूचुः पीड्यमानाः सर्वे प्राञ्जलयो नृप नो जिघांससि किन्त्विन्द्रभ्रातरो मरुतस्तव मा भैष्टभ्रातरो मह्यं यूयमित्याह कौशिकः अनन्यभावान् पार्षदानात्मनो मरुताङ्गणान् न ममारदितेर्गर्भः श्रीनिवासानुकम्पया बहुधा कुलिशक्षुण्णो द्रौण्यस्त्रेण यथा भवान् सकृदिष्ट्वादिपुरुषं पुरुषो याति सात्मताम् संवत्सरं किञ्चिदूनन्दित्या यद्धरिरर्चितः सजूरिन्द्रेण 50 मरुतो भवन् व्यपोह्यमातृदोषन्ते हरिणा सोमपाकृताः दितिरुत्थाय ददृशे कुमाराननलप्रभान् इन्द्रेण सहितान् देवी पर्यतुष्यदनिन्दिता थेन्द्रमाहताताहम् आदित्यानां भयावहम्
अपत्यमिच्छन्त्यचरं व्रतमेतत् सुदुष्करम् एकः सङ्कल्पितः पुत्रः सप्त सप्ताभवन् कथम् यदि ते विदितं पुत्रसत्यं कथय मामृषा इन्द्र उवाच अम्बतेऽहं व्यवसितमुपधार्यागतोऽन्तिकम् लब्धान्तरोच्छिदं गर्भमर्थबुद्धिर्न धर्मवित् कृतो मे सप्तधा गर्भ आसन् सप्तकुमारकाः तेऽपि चैकैकशो वृक्नाः सप्तधा नापि मम्रिरे ततस्तत्परमाश्चर्यं वीक्ष्याध्यवसितं मया महापुरुषपूजायाः सिद्धिः कार्यानुषङ्गिणी आराधनं भगवत ईहमाना निराशिषः ये तु नेच्छन्त्यपि परन्ते स्वार्थकुशलाः स्मृताः आराध्यात्मप्रदं देवमात्मानं जगदीश्वरम् को वृणीत गुणस्पर्शं बुधस्यान्नरकेऽपि यत् तदिदं मम दौर्जन्यं बालिशस्य महीयसी क्षन्तुमर्हसि मातस्त्वं दिष्ट्या गर्भो मृतोत्थितः श्रीशुक उवाच इन्द्रस्तयाभ्यनुज्ञातः शुक्लभावेन तुष्टया मरुद्भिः सह तान्नत्वा जगामत्रिदिवं प्रभुः एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि मङ्गलं मरुतां जन्म किं भूयः श्रोतुमिच्छसि राजोवाच व्रतं पुंसवनं ब्रह्मन् भवता यदुदीरितं तस्य वेदितुमिच्छामो येन विष्णुः प्रसीदति श्रीशुक उवाच शुक्ले मार्गशिरे पक्षे योषिद्भर्तुरनुज्ञया आरभेत व्रतमिदं सार्वकामिकमादितः निशम्य मरुतां जन्म ब्राह्मणाननुमन्त्र्य च स्नात्वा शुक्लदती शुक्ले वसीतालङ्कृताम्बरे पूजयेत् प्रातराशात् प्राक् भगवन्तं श्रिया सह उपचारैः षोडशभिरुपतिष्ठेत मन्त्रतः नमस्ते निरपेक्षाय पूर्णकाम नमोऽस्तु ते महाविभूतिपतये नमः सकलसिद्धये यतस्त्वं कृपया भूत्या तेजसा महतौजसा जुष्ट ईशगुणैः सर्वैः स्तुतोऽसि भगवान् विभुः विष्णुपत्निमहामाये महापुरुषलक्षणे प्रियेथा मे महाभागे लोकमातर्नमोऽस्तु ते ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सह महाविभूतिभिः बलिमुपाहरामि इति अनेन हरहर्मन्त्रेण विष्णोरावाहन अर्घ्यपाद्योपस्पर्शनस्नानवासोपवीतभूषणगन्धपुष्पधूपदीपोपहाराद्युपचारांश्च समाहित उपाहरेत् हविष्येषन्तु जुहुयादनले द्वादशाहुतीः ॐ नमो भगवते महापुरुषाय महाविभूतिपतये स्वाहेति श्रियं विष्णुं च वरदावाशिषां प्रभवावुभौ भक्त्या सम्पूजयेन्नित्यं यदीच्छेत् सर्वसम्पदः प्रणमेद्दण्डवद्भूमौ भक्तिप्रम्वेण चेतसा दशवारं जपेन्मन्त्रं ततस्तोत्रमुदीरयेत् युवान्तु विश्वस्य विभुजगतः कारणं परम् इयं हि प्रकृतिः सूक्ष्मा मायाशक्तिर्दुरत्यया तस्या अधीश्वरः साक्षात् त्वमेकः पुरुषः परः त्वं सर्वयज्ञ इज्येयं क्रियेयं फलभुग्भवान् गुणव्यक्तिरियं देवी व्यञ्जको गुणभुग्भवान् त्वं हि सर्वशरीरात्मा श्रीः शरीरेन्द्रियाशया नामरूपे भगवती प्रत्ययस्त्वमपाश्रयः यथा युवान् त्रिलोकस्य वरदौ परमेष्ठिनौ तथेमा उत्तमश्लोकसन्तु सत्या महाशिषः इत्यभिष्टूय वरदं श्रीनिवासं श्रिया सह तन्निस्सार्योपहरणं दत्त्वा च मनमर्चयेत्
ततस्तुवाना स्तोत्रेण भक्तिप्रह्वेण चेतसा यज्ञोच्छिष्टमवघ्राय पुनरभ्यर्चयेद्धरिम् पतिञ्च परया भक्त्या महापुरुषचेतसा प्रियैस्तैस्तैरुपनमेत् प्रेमशीलः स्वयं पतिः बिभ्र्यात् सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि दम्पत्योरुभयोरपि पत्न्यां कुर्यादनर्हायां पतिरेव समाहितः विष्णोर्व्रतमिदं बिभ्रन्न विहन्यात् कथञ्चन विप्रान् स्त्रियो वरवतीः स्रग्गन्धबलिमण्डनैः अर्चेदहरहरभक्त्या देवन्नियममास्थिता उद्वास्य देवं स्वे धाम्नि तन्निवेदितमग्रतः अद्यादात्मविशुद्ध्यर्थं सर्वकामाप्तये तथा एतेन पूजाविधिना मासान् 12 यनम् नीत्वा चोपरमेत् साध्वी कार्तिके चरमे हनी श्वोभूतेप उपस्पृश्य कृष्णमभ्यर्च्य पूर्ववत् पयश्रुतेन जुहुयाच्चरुणा सह सर्पिषा पाकयज्ञविधानेन 12 पतिः ब्राह्मणान् भोजयेद्भक्त्या त्वन्नाद्यैर्द्वादशात्मवित् तेभ्यो दद्यात्तिलान् राजन् सोदपात्रानिडान्वितान् आशिषः शिरसा दायद्विजैः प्रीतैः समीरिताः प्रणम्य शिरसा भक्त्या भुञ्जीत तदनुज्ञया आचार्यमग्रतः कृत्वा वाग्यतः सुसमाहितः दद्यात्पत्न्यै च रोष्येषं सुप्रजास्त्वं सुसौभगम् एतच्चरित्वा विधिवद्व्रतं विभोरभीप्सितार्थं लभते पुमानिः स्त्रीर्वा तदास्थाय लभेत सौभगं श्रियं प्रजाञ्जीवपतिं यशो गृहान् कन्यापि विन्देत समग्रलक्षणं पतिं त्ववीरा हतकिल्बिषा गतिम् मृतप्रजा जीवसुतान् धनेश्वरी सुदुर्भगा सुभगा रूपमग्र्यम् विन्देद्विरूपा विरुजो विमुच्यते य आमयावीन्द्रियदेहकल्पः एतत्पठन्नभ्युदये च कर्मण्यनन्ततृप्तिं पितृदेवतानाम् तुष्टाः प्रयच्छन्ति समस्तकामान् होमावसाने हुतभुक् श्रीहरिश्च राजन्महन्मरुतान् जन्म पुण्यन्दितेर्व्रतं चाभिहितं महत्ते